ह्रीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी शां शै शुं मे शुभम् कुरु हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः कं चं तं तं पं यं शं ह्रीं धूं ऐं वीं हं शं धियाग्रं त्रोटय दीप्तम् कुरु स्वाहा वां ह्रीं ॐ पार्वती पूर्णा खां ह्रीं ॐ खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् कोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवी हीना सप्तशतीम् पठे न तस्य जायते सिद्धि शरण्ये रोदनम् यथा।